यत्तं दुर्गणामासी दुर्गणाग्नय्यागच्छय्यागच्छय्य तिष्ठय्य सन्निध्यय्य सन्निधस्त्वप्रतिष्ठानं कुरु यदि एवं पुष्पे दुर्गणामाग्नय नमः सदूपं दुर्गणामाग्नय नमः एवं दुर्गणामाग्नय नमः भविन्नवित्तं दुर्गणामाग्नय नमः ओम विश्वदां च सुधिया वैष्णव वश्यभो नमो नमः रतिभ्यो वरभिवश्यभो नमो नमः कृत्तिभ्यो समृद्धवश्यभो नमो नमः नमो महद्भो पार्वतीवश्यभो नमः स्वाहा नमो तक्षभो तकेवश्यभो नमो नमः कुललिभ्यो कर्मणिवश्यभो नमो नमः निषभिभ्यो पुंजुष्पच्छभो नमो नमः शनिभ्यो मृगवश्यभो नमः स्वाहा नमः शपतिवश्यभो नमो नमः भवाय च रुद्राय च नमः सर्वाय च पुष्पते च नमः देवग्रीवाय शितिकान्ताय च स्वाहा नमो शब्द शपति वश्यभो नमो नमः भवाय च रुद्राय च नमः सर्वाय च पुष्पते च निरुग्राय च श्रीकण्ठाय च स्वाहा नमः कपालदिने च पुत्रकेशाय च नमः सहस्रकाय शतधन्वने च नमः दिदिशाय च शिवीं विष्टाय च नमः विरिष्टमाय चेषुमती च स्वाहा नमः हस्याय च अमनाय च नमः बृहती च वर्ष्याय च नमः बद्धाय च समृद्धाय च नमः अद्यग्राय च प्रमथाय च स्वाहा नमो आसवे चटिराय च नमः शीघ्राय च सिद्धाय च नमः उज्जयाय च शनाय च नमः नदाय च दीपाय च नमः स्वाहा नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वाय च ऊर्जाय च नमः मध्यमाय च चप बलभाय च नमः जगन्नाय च वदनाय च स्वाहा नमः शुक्लाय च प्रतिसज्जाय च नमः जम्याय च खिमाय च नमः शुक्लाय च वश्यन्नाय च नमः पूर्वाय च शल्लाय च स्वाहा नमः वन्याय च कक्षाय च नमः शवाय च पतिशवाय च नमः अशुष्येना च शूरथाय च नमः शूराय च अववेदिने च नमः स्वाहा नमः बुल्मिने च